श्रीरुद्राय नमः पातालभोगेश्वराय नमः कृन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः ॐ नमः शिवाय नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन विशुद्धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते अस्तायूनां पतये विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। श्रीरुद्राय नमः। ओम एकदन्ताय नमः, ओम कपिलाय नमः, गजकर्णकाय नमः, ओम लंबोदराय नमः, ओम विकटाय नमः, विघ्नराजाय नमः, अंगनाधिपाय नमः, ओम धूमकेतवे नमः, अंगनाध्यक्षाय नमः, फालचंद्राय नमः, ओम गजाननाय नमः, वक्रतुण्डाय नमः, शूर्पकर्णाय नमः, ओम हेरम्बाय नमः, स्कन्दपूर्वजाय नमः, सर्वसिद्धिप्रदायकाय नमः। भूर्भुवस्सुवराप ओम तये नमो नमः। अलंकरणार्थाक्षतैः पुष्पैः पूजया। श्रीरुद्राय नमः पातालभोगेश्वराय नमः। पातालभोगेश्वर स्वामिनः पार्वती परमेश्वरी समेत आलय परिवाराधिष्ठान देवता समेत श्री मौद्गल्य महर्षिणः श्री पातालभोगेश्वर स्वामिने नमो नमः। श्रीरुद्राय नमः। ओम स्वामिनः त्र्यम्बके जामहे सुगन्धिं पुष्टिवर्धनं मुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् दर्शयित्वा ॐ पीठमध्याधारसत्यै नमः। कूर्माय नमः, वराहाय नमः, अनन्ताय नमः, दिग्गजेभ्यो नमः, प्राद्वारे द्वारश्री नमः, धात्रे नमः, धात्रे नमः, दक्षिणद्वारे द्वारश्री नमः, चण्डाय नमः, प्रचण्डाय नमः, पश्चिमद्वारे द्वारश्री नमः, बलाय नमः, प्रबलाय नमः, मध्ये उत्तरद्वारे द्वारश्री नमः, बलाय नमः, प्रबलाय नमः, मध्ये चक्षत्यै नमः, मायाशक्त्यै नमः, क्रियाशक्त्यै नमः, दुर्गाय नमः, गणपतये नमः, क्षिञ्चेत्रबालगं मध्ये श्वेतद्वीपाय श्वेतद्वीपमध्ये कल्पवृक्षाय नमः, कल्पवृक्षस्याधस्तादत्र सिंहासनाय नमः, अत्र सिंहासनमध्ये श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिने नमो नमः। ओम श्रीरुद्राय नमः। त्र्यम्बके यजामहे सुगन्धिं पुष्टिवर्धनं मुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वामिनः सद्योजातं प्रपद्यामि इत्यावाहयामि। ओम सद्योजाताय वै नमो नमः इत्यासनं समर्पयामि भवे भवेन। श्रीरुद्राय नमः। पादयोः पाद्यं समर्पयामि अतिभवे भव स्वामामस्तयोर्घ्यं समर्पयामि भगवद्भवाय नित्याचमनीं समर्पयामि वामदेवाय नमः। स्नानं समर्पयामि ज्येष्ठाय नमः। वस्त्रं समर्पयामि श्रेष्ठाय नमः। उपवीतं समर्पयामि रुद्राय नमः। आभरणं समर्पयामि। ओम श्रीकालाय नमः। ओम श्रीकालाय नमः। गन्धान् धारयामि कालाय नमः। गन्धान् धारयामि कलाविकरणाय नमः। ओम इत्यक्षतान् समर्पयामि। ओम भवाय देवाय नमः, सर्वाय देवाय नमः, ईशानाय देवाय नमः, वैश्वदेवाय देवाय नमः, रुद्राय देवाय नमः, उग्राय देवाय नमः, भीमाय देवाय नमः, देवाय नमः। ओम श्रीरुद्राय नमः। ओम बलाय नमः। ओम श्रीरुद्राय नमः। ओम बलाय नमः। परिमलधूपमाघ्रापयामि। ओम यत्पुरुषं यतधोगतधाव्यकल्पयन्नमुखङ्किमस्य कौ बाहु कागुरु पादावक्ष्येते। ओम ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः वद्भ्यागुं शूद्रो अजायत। श्रीरुद्राय नमः। ओम बलाय नमः। दीपं दर्शयामि। साक्षात् प्रत्यक्ष दीपं दर्शयामि। बलप्रमथनाय नमः। साक्षात् प्रत्यक्ष दीपं दर्शयामि। सर्वभूतदमनाय नमः। काले नैवेद्यं नमः। ओम अथ नैवेद्यं दुर्गादेवस्य जनः प्रचोदयातु। सत्यन्वत्तेन प्रशंसामूर्तं संपुतवस्त्रमसि श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिने नमो नमः। अदलीफलपूर्वक नारिकेलशुक्रान् निवेदयामि। प्राणाय स्वाहा, पानाय स्वाहा, ज्ञानाय स्वाहा, दानाय स्वाहा, स्मानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृताभिधानं सततभोजनं समर्पयामि। हस्तपादौ प्रक्षाल्य मुखे शुद्ध आचमनीयं समर्पयामि। मनोन्मनाय नमः। श्री पार्वती परमेश्वरी समेत पातालभोगेश्वर स्वामिने नमो नमः। ताम्बूलं समर्पयामि। सर्वनामन्तरं शुद्ध आचमनीयं समर्पयामि। अथ नीराजनं पातालभोगेश्वर स्वामिने ओम
सहस्रहुनि हर नमः पार्वतीपतये हर हर महादेव हर लक्ष्मीरमणवरद गोविन्द गोविन्द ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीरुद्राय नमः वेदोक्तद्रव्यस्वर्णमन्त्रपुष्पाञ्जलिं समर्पयामि ओं ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवमात्मप्रदक्षिणपूर्वक नमस्कारान् समर्पयामि नैना श्रीरुद्रप्रीतया अर्चनं भगवान् सर्वात्मकफलं श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिनः दिव्यचरणारविन्दार्पितमस्तु अनेन पुनः पूजां दृश्ये ओं श्रीरुद्राय नमः ओं सत्योजातप्रपद्यामि इत्यावाहयामि सत्योजाताय वै नमः इत्यासनं परं भवेन इति पादयोः समर्पयामि भवेत् भवस्वामस्ति अर्घ्यं समर्पयामि भगवद्भवान् इत्यात्मने समर्पयामि देवाय नमः श्रीरुद्राय नमः ओम विग्रहदेवनमस्ते भगवायास्ते शास्त्रमेतजान्यमस्मन्नेव बन्धुताः श्रीरुद्राय नमः श्रीरुद्रस्यानुष्ठच्छन्दः चन्द्रसमूर्तिस्वरूपो योऽसावादित्यः पवनपुरुषस्य रुद्राग्निकरतसारमायां कायागं श्रीरुद्राभिषेकेन योगः ओम सकलस्य श्रीरुद्राध्याय श्रीरुद्रो देवतायिका गायत्री छन्दः तिस्रः प्रभः तस्य पङ्क्तयः सप्तानुष्ठुभः सुवेजत्य परमेश्वरी श्री पार्वती परमेश्वरी समेत पातालभोगेश्वर स्वामिनः प्रीत्यर्थभस्माभिषेकाध्ययन योगः ओम नमः शम्भवे चाग्निहोत्रात् प्रेङ्गुष्ठाभ्यम योगभवे च दर्शवर्णमासात्मदर्शरी भैरमश्चन्द्राय च चातुर्मास्यात्मने मध्यमाभ्यर्मविस्त्राय च नरूढवक्षबन्धात्मनारामिका भैरमशिवाय च त्रियतिष्ठमात्मने कनिष्ठिकाभ्यर्म शवत्राय च सर्वप्रत्वात्मने कर्दमुष्टाभ्यर्मणं शम्भवे चाग्निहोत्रात्मने हृदयाय नमः योगभवे च दर्शवर्णमात्मने सरसे स्वाहा नमः शिन्द्राय च चातुर्मास्यात्मने शिखाय विशुद्धमयस्त्राय च नरूढवक्षबन्धात्मने कुचाय नमः शिवाय च त्रियतिष्ठमात्मने त्रत्रयाय वसुरे शवत्राय च सर्वप्रत्वात्मनास्त्राय फटु भूर्भुवस्वरबन्धः ध्यानम् ओम आपातारणभस्थलान्तभुवनब्रह्माण्डमाविस्फरज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः अस्तोकाब्दतलक्रमीशमनिसमृद्रान्वाकाञ्चबन्ध्यायेदीप्सितसिद्धये धृतिवतं विप्रभिषिञ्चेत् शिवं ब्रह्माण्डव्याप्तदेहा भसनहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कबद्धाः कलितशशिकलाश्चण्डको दण्डहस्ताः त्रियक्षार्द्राक्षभूषाः प्रणतभयहराः शाम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तसौख्यम् ओं श्रीरुद्राय नमः ओं श्रीरुद्राय नमः ओं शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यतश्च मे भक्तश्च मे धृतश्च मे चिन्ताश्च मे भक्ताश्च मे क्षेमश्च मे धृतश्च मे विश्वश्च मे महश्च मे भूश्च मे ज्ञात्यश्च मे भूश्च मे प्रसूश्च मे वीरश्च मे भजश्च मे अर्धञ्च मे मृतश्च मे यक्ष्मञ्च मे नामयुश्च मे श्रीवादिश्च मे दीर्घायुष्मञ्च मे नमश्चञ्च मे भजञ्च मे सुगञ्च मे शयनञ्च मे सुषाच मे सुदिनञ्च मे ओम शांति शांति शांतिः ओम श्रीरुद्राय नमः ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषशिवतमा शिवं बभूवते धनुः शिवाशरव्या यात वतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवातन्तमजागरितन्ताभुजाकुशीः यामुसिञ्चितन्तहस्ते हरस्वस्तरे शिवाङ्गरित्रताङ्गुर्वाहि पुंसीः पुरुषं जगतु शिवेन वदसात्वादरिसाक्षावदामसि यथा नः सर्वमिज्जगतलक्ष्मगुं सुमना असतु अध्यवोचदन्तिवक्ता प्रथमोदयीर्योऽभिषतु अभिगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्य मङ्गलः ये चेमागुं रुद्रा अभितो दृक्षश्रिताः सहस्र शोभै सागुं हेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुद हार्यः उतैनं विश्वभूतानि सदृष्ट्वा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तवम्भयो रात्रियोज्यां याश्च ते हस्त इषवः पराता भगवो वपात् अवतत्यधनुस्वगं सहस्राक्षसते शुभे
निशीर्य शय्यानामुखा शिवो न सुमनाभवा विद्यन्धनस्तपर्दिनो विसंयोपानवागुम्पुता अनेशन्नस्येषवाधुरस्य निषन्दति जाते हे शर्मे दृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वकस्त्वम यक्ष्मजा परिभुजा नमस्ते अस्त्वायुधायाना तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यपिशुधस्तवारे अस्मन्निधे हितम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यवाहवे सेनाङ्गे दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्वसीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः ॐ नमः शिवाय नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निसङ्गिने सेनानां पतये नमो नमो निसङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघापुंसद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नाट्यञ्चरभ्य प्रवृन्तानां पतये नमो नमः उष्णीषिने गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमभ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्धियद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः ॐ नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगनाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयोभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः ॐ नमः शिवाय नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च धिराय च नमः शीघ्रियाय च शीघ्रियाय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च भगद्भाय च नमो जघन्याय च बुध्नियाय च
नमः स्वभ्याय च प्रतिसर्ग्याय च नमो व्याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरथाय च नमः शूराय च वभिन्धते च नमो वर्मिणे च वरुधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमो नाद्याय च वैशन्ताय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वथ्याय च नमः काट्याय च लीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च भाग्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रभाग्याय च नमः हिरण्याय च प्रवथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च वृत्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्ण्याय च नमः पर्ण्याय च वर्णशद्याय च नमो पग्रमाणाय च भिघ्नते च नमः आक्षिपते च प्रक्षिपते च नमो भक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ॐ द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां वसूनां माभेर्मा रोमो येषां किञ्चन ममतु याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडति वसे इमागुं रुद्राय तमसे कपद्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यच्छञ्चयोष्टमुनराय जय पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्धतं मान उक्षन्त मुतमान उक्षितं मानो बधीः पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः मानस्वकेतनगे मान आयुषि मानो गोषुमानो अश्वे शरीरिषः वीरान् मानो रुद्रभामितो बधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उदपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षातुनाथ च देव ब्रो यथा च नः शर्म यच्छ विबर्हाः स्तुहि श्रुतं गर्तसतं युवानं मृगन्न भीम मुपहत्रमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तवरिद्वेषस्य दुर्मतिरघायोः अवस्थिरामथवद्भ्यस्तनुष्वभीभ्यवस्तोकाय तनयाय मृडय मेढस्तम शिवतम शिवो नः सुमना भव
परमे वृक्ष आयतन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकृत विलोहितनमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्राधिभूम्या तेषां सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवकुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो शिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनानो ये वथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने वा धन्वानि तन्मसि ॐ य असौ ॐ सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासाम् ईशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्राधिभूम्यां तेषां सहस्रयोजने वा धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवकुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो शिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने वा धन्वानि तन्मसि ॐ नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषामन्नं वातो वरुषमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते न प्रणयञ्चते यद्विष्णोयश्च न द्वे स्थितं भो जम्भे दधामि त्रयम्बकं यजामहे सुबन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि यमामृतातु ये ते सहस्रमयुतं वासा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रोमा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ अग्नाविष्णो सजोषसेमा वर्धन्तु वाङ्गिरः पुण्यैर्वाजेभिरागतं वागश्च मे प्रसवश्च मे प्रकृतिश्च मे प्रसिद्धिश्च मे धैर्यश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च माधीतिं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रश्च मे रक्षश्च मे बलश्च मे ओजश्च मे सहश्च मे आयुश्च मे जराच मे आत्मा च मे कलोश्च मे शर्म च मे वर्म च मे इंगानि च मे स्थानि च मे परोगंश च मे शरीराणि च मे ओम नमः शिवाय जैष्ठ्यं च माध्यवत्यं च मे मन्युश्च मे भ्रामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रथमा च मे वस्मा च मे द्राघ्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मे अर्धं च मे अध्यश्च मे गुप्तं च मे गुप्तिश्च मे मतिश्च मे सुमतिश्च मे ओम शं च मे मजश्च मे प्रज्ञं च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च
मे दन्ता च मे धत्ता च मे क्षेमश्च मे घृतश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसौश्च मे शीरञ्च मे लजश्च महर्तञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ॐ ऊर्च मे सुमृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सिद्धिश्च मे सपीतिश्च मे कृषश्च मे वृष्टिश्च मे चैत्रञ्च मे औद्धत्यञ्च मे रयश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे बहुच मे प्रभुच मे बहुच मे भूजश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षतिश्च मे पूयवाश्च मेऽन्नञ्च मे क्षुच्च मे बृहदश्च मे यवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे ॐ शान्तिः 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 ॐ नमः शिवाय तच्छंयोरामृणीमहे गात्रं यज्ञाय गात्रं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्ववञ्जिगात् भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा वृषः सहस्राक्षः सहस्रपात् भूमिं विश्वता वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष वेदं सर्वं यद्भूतं यच्छभव्यं तामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमातोज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदय पुरुषः पादोऽस्येहा भवात् पुरः ततो विश्वं यक्रामतु शासनान शने अभि तस्मात् विराट जायता विराट पुरुषः स जातात्यरिच्यता पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्पतां सन्तस्य सीदाच्यं ग्रीष्म यद्धमः शरद्धविः सप्तास्या संपरिधयः त्रिसप्त समिधा प्रताः देवा यज्ञं तन्वानाः अबद्धनन् पुरुषं पशुं तयज्ञं बर्हिष प्रोक्षन्न पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः अमृतं प्रसदाच्यं वसोवस्ताश्चक्रे वायुज्ञानो अरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः तस्सामानजज्ञरे छन्दापुंसजज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादश्वाजायन्त एके च भयाततः गावः यज्ञरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कथिताद्यकल्पयन् मुखं किमस्य कौ बाहु का गुरुपादा उच्येते ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः पृतः ऊरुदस्य यद्वैश्यः प्रभ्यागुम् शूद्र अजायत चंद्रमा मनसो जातः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रातो तथा लोपागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि चित्य धीरः नामानि कृत्वा भिवतं यदास्ते धाता पुरस्ताद्यमुदा जहारा शुक्रः प्रविद्वान् प्रतिशस्ततस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्थात् अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्देहनाकं महिमानस्य चिन्तेऽत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथग्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजान्नमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्थात् विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय
ब्राह्मये ऋचं ब्राह्मणं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा तच्छंयोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वमधिगात भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ओम शांति शांति शांतिः ओम जातवेदसे सुनवाम सोममराति यतो निदः तवेदः सनः परशतति दुर्गाणि विश्वानादेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति भरति दुर्गाणि विश्वा पूश्च पृथिवी बहुला न उर्वी भवात्वकाय तनयाय संयोः विश्वान्नो दुर्गः जातवेदः सिन्धुं ननाव दुरिताति परिषि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तरूणां प्रतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्थातु सनः परषदिति दुर्गाणि विश्वाक्षामद्देव अतिदुरितात्यग्निः प्रद्राशितमीड्यो अध्वरेषु सनाच्छहोता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायुधस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णो रणसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्तान् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयातु भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वागुंसस्तनुभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिश्चनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शांति शांति शांतिः नमो ब्रह्मणे नमो स्वग्नये नमः पृथिव्यै नमो औषधीभ्यः नमो वाचस्पतये नमो विष्णवे बृहते करोमि ओम शांति शांति शांतिः ओम पृथिवी शान्ता शान्तिना शान्ता सामे शान्ता शुचगुं शमयतु अंतरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्यौ शान्तिर्दिशः शान्तिरवान्तर दिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरावः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः ओम सद्वासिजामयजुषा प्रजामायुद्धनञ्जान् ओम शान्ति शान्ति शान्तिः ओम शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओम शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्ति शान्ति शान्तिः
शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ एते सहस्रमयुतं वासा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां गृध्रसृद्रोमा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः गौरीमिमाय शरणाय गच्छत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवसि सहस्राक्षरा परमेद्यमन्न हर नमः पार्वतीपतये हर हर महादेव हर ओम नमः शिवाय श्री रुद्राय नमः ओम ज्येष्ठाय नमः वस्त्रं समर्पयामि ओम ज्येष्ठाय नमः वस्त्रं समर्पयामि ओम श्रेष्ठाय नमः उपवीतं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि ओम रुद्राय नमः आभरणं समर्पयामि ओम कालाय नमः ओम कालाय नमः ओम कालाय नमः गन्धान् धारयामि ओम कालाय नमः गन्धान् धारयामि ओम कलविकरणाय नमः इत्यक्षतान् समर्पयामि ओम भवाय देवाय नमः ओम शर्वाय देवाय नमः ओम ईशानाय देवाय नमः ओम वसुपतेर्देवाय नमः ओम रुद्राय देवाय नमः ओम उग्राय देवाय नमः ओम भीमाय देवाय नमः ओम महते देवाय नमः ओम भवस्य देवस्य पत्न्यै नमः ओम सर्वस्य देवस्य पत्न्यै नमः ओम ईशानस्य देवस्य पत्न्यै नमः ओम वसुपतेर्देवस्य पत्न्यै नमः ओम रुद्रस्य देवस्य पत्न्यै नमः ओम उग्रस्य देवस्य पत्न्यै नमः ओम भीमस्य देवस्य पत्न्यै नमः ओम महतो देवस्य पत्न्यै नमो नमः ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आकार्याय च लाड्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय चोल्लप्याय च नमः ऊर्व्याय च शून्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमानाय च भिघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो वक्रिकेभ्यो देवानां हृदयेभ्यः नमो क्षीणकेभ्यो देवानां हृदयेभ्यः नमो चिन्वत्केभ्यो देवानां हृदयेभ्यः नमः आनर्हतेभ्यो देवानां हृदयेभ्यः नमः आमीवत्केभ्यो देवानां हृदयेभ्यः ओम नमः शिवाय ओम बलाय नमः ओम बलाय नमः
प्रत्यक्ष प्रज्वलित दीपं दर्शयामि प्रत्यक्ष प्रज्वलित दीपं दर्शयामि धूप दीपान्तरं शुद्ध आचमनीयं समर्पयामि काले नैवेद्यं ददाति श्रीरुद्राय नमः ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन प्रसञ्चामृतं समृतोऽवस्त्रमसि ओम श्री आलय परिवार देवता समेत श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः कदली फल नारिकेल शकल शुष्क खर्जूर शुष्क द्राक्षा निवेदयामि ओम नमः शिवाय ओम प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा मदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीं समर्पयामि अमृतावधान सूत्रावचनं समर्प्य हस्तवदवृक्षं मुखे शुद्ध आचमनीयं समर्पयामि ओम मनोन्मनाय नमः ओम नमः शिवाय ओम मनोन्मनाय नमः श्रीरुद्राय नमः मनोन्मनाय नमः ताम्बूलं समर्पयामि चरवनानन्तरं शुद्ध आचमनीयं समर्पयामि अघोरेभ्यः इति नीराजनम् ओम नमः शिवाय अघोरेभ्यः इति नीराजनम् शुद्ध आचमनीयं समर्पयामि ओम नमस्करोमि श्रीरुद्राय नमः श्रीरुद्राय नमः कर्पूरामृतं दर्शयामि श्रीरुद्राय नमः ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओम राजाधिराजाय प्रसक्तसाहिने नमो वै श्रवणाय ब्रह्मणे समेता मानता मतामाय वक्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्परात्मः तत्सत्यभूतेषु गुहायां विश्वमूर्तिषु त्वयज्ञस्त्वं शक्तारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपोज्य वीरसौमतं ब्रह्म भूर्भुवस्सुवरम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् वेदोक्तदिव्यस्वर्णमन्त्रं पुष्पाञ्जलिं समर्पयामि ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ओम नमः शिवाय श्रीरुद्राय नमः वेदोक्त दिव्य स्वर्ण मंत्र पुष्पांजलिं समर्पयामि भावनया आत्म प्रदक्षिण पूर्वक नमस्कारान् समर्पयामि ओम छत्रचामराग सर्वोपचार पूजां समर्पयामि नमः ओम नमः शिवाय ओम नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः अनेन श्री पार्वती परमेश्वरी समेत पाताल भोगेश्वर श्रीरुद्राय नमः पाताल भोगेश्वराय नमः श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः कर्पूरानंद मंगल दिव्य वैभव नीराजनं दर्शयामि नीराजनान्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वती पतये हर हर महादेव हर ओम आपातारंभस्थलांत भुवन ब्रह्मांड विस्फुज्य स्फाटिकलिंगमौलिविलसत्
पूर्णेन्द्रवान्तामृतैः श्लोकामृतलोकमीशमनिसमुद्रानुवाकाञ्जपन्नो धियायेदीप्सिते सिद्धये धृजविदं विप्रभिषिञ्चेत् शिवं ब्रह्माण्डव्याप्तदेहा भसते मरुचा भासमाना भुजङ्गैः कण्ठे कालाः कवर्गाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षभूषा प्रणतभयहराः शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ नमः शिवाय। श्री पार्वती परमेश्वरी समेत ओं श्री पातालभोगेश्वर स्वामिने नमो नमः। ओं शंच मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यतश्च मे भगश्च मे श्रीनञ्च मे यन्ताश्च मे भक्ताश्च मे क्षेमश्च मे धृतश्च मे विश्वश्च मे महश्च मे गम्भश्च मे ज्ञात्रश्च मे सूश्च मे प्रसूश्च मे श्रीरञ्च मे रजश्च मे अर्जञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवादश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भजञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे। ओम शांति शांति शांति। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमंजमोदोषये नमः। नमस्ते अष्टधन्वने बाहुभ्यां कृते नमः। यात यशस्वतमा शिवं बभूवते धनुः शिवासरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरापातकाशिनी तयानस्तनुभाषन्तमया गिरिशन्ताभिषाभिषीः यामशिञ्जलिशन्तहस्ते धर्ष्यस्तवे शिवाञ्जलित्रतां कुर्माभिपुंसि पुरुषं जगतु शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिच्छगदयक्ष्मगुं सुमना असतु अभ्यवोददशभक्ता प्रथमोदयिव्योऽक्षतु अभिगुश्च सर्वाञ्जभयं सर्वा आश्चयातधान्यः असौ यस्ताम्रोऽर्णतमभ्रस्वमङ्गलः एवमागुं रुद्राभितो विश्वश्रुतास्तहस्रतो वै इमदे असौर्यो सर्पतिनीलपुरीभोगिनोरितः उदैनं लोपादृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानि सर्विश्वामृडयातिनः नमो अस्तनीलग्रीवाय सहस्राक्षाय मेषसे अथो ये अस्य दत्त्वा नमोदन्तेभ्यो परं नमः नमं च धन्वस्तुम्भयोरात्रयोस्यात् यास्ततयः विषवः परासा भगवोपपात् अवदत्यशनस्वं सहस्राक्षसुते शुभे नित्यज्ञ संज्ञाना मुखा शिवनः सुमना भवा विज्ञन्धनः कपर्दिनो विषव्योपाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वरे परिते धन्वनो हेतिरस्मान् वृणप्तु विश्वतः अथो य इषुभिस्तवारे अस्मन्निधे हितम्। ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय ओम सदाशिवाय श्रीमन्महादेवाय नमः। ओम नमो हिरण्यवाहवे सेनाम्ये सुतान्तये नमो नमो दक्षेभ्यो हरिकेशेभ्यः पशूनाम्पतये नमो नमः सत्पिञ्जराय त्वसीमते पथीनाम्पतये नमो नमो बभ्रुषाय व्याधिनेन्नानाम्पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम्पतये नमो नमः सत्पिञ्जराय त्वसीमते पथीनाम्पतये नमो नमो भवस्य हेत्यै जगताम्पतये नमो नमो रुद्रायातताविने क्षेत्राणाम्पतये नमो नमः सूताय हन्त्याय मनानाम्पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम्पतये नमो नमो मन्त्रिणे वानुजाय कक्षाणाम्पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनाम्पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनाम्पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम्पतये नमः। ओम नमः शिवाय नमः सहमानाय व्याधिनीनाम्पतये नमो नमः ककुभाय निषङ्गिने स्तेनानाम्पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणाम्पतये नमो नमो वञ्चते परिवञ्चते स्तायूनाम्पतये नमो नमो निचेरवे परिचरायारण्यानाम्पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णताम्पतये नमो नमो सिमभ्यो नक्तञ्चरभ्य प्रवृन्तानाम्पतये नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानाम्पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः
आयच्छद्भ्यो सृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्धियद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विद्धियन्तीभ्यश्च वो नमो नमः गणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्योऽर्थ कारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यः निषादेभ्यश्च वो नमो नमः ईशुकृद्भ्यो गन्धकृद्भ्यश्च वो नमो नमो मृगयभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः ओम नमः शिवाय ओम नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मीढुष्टमाय चेषुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वरशीयसे च नमो वृद्धाय च समृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ओम नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्ठाय च नमो जघन्याय च उद्ध्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरुथिने च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च ओम नमो दुन्दुभयाय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निसंगिने चेषधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ओम हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम नमस्तीर्थ्याय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च तरणाय च नमः आतार्याय च लात्याय च नमः शिष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च ओम नमः हिरण्याय च प्रवत्स्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसप्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च शून्याय च नमः पन्याय च वर्णशत्याय च नमो पव्रमाणाय च भिघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्रिकेभ्यो देवागुंहृतयेभ्यो नमो विक्षीणकेभ्यो नमो विचन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ओम द्रापे अंधस
वनस्पते दरिद्रन्नीललोहिता एषां पुरुषाणाम् एषां पशूनां माभेर्मा रोमो एषां किञ्चन मम तु याते रुद्र शिवातनो शिवा विश्वाः भेषजी शिवार्द्रस्य भेषजी तजानो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं मुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्चयाश्च मुनिरायजे पिता तदस्याम तवरुद्रप्रणीतौ मानो महान्तमुतमानोऽर्धकं मान उक्षन्त मुतमान उक्षितं मानवधीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषरीरिषः वीरान् मानो रुद्रभावितोऽवधीरः विस्मन्तो नमसा विधेमते आरात्ते गोधन उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो देव ब्रूह यथा च न शर्म यच्छ विपरुहा सहस्रगन्धर्तसदैवानं मृदन्न भीम मुपहत्रुमुग्रं मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः पर्णो रुद्रस्य हेतुर्वृणक्तपरित्वेषस्य दुर्मतिरथायोः अवस्थिरा मुखवद्भ्यस्तनुष्व मेढवस्त्वकायतनयाय मृडया मेढस्तमशिवतमशिवो नः सुमना परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मिन्निव पन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशान भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयावशिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जुनानो ये पथाम्बधिरक्षय ऐलवृदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निसंगिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजनेव धन्वानि तन्मसि ॐ नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये द्वियेषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते न मृडयन्तु ते जन्तुष्मो यश्च नो द्वेयस्थितं वो जम्भे दधामि ॐ त्र्यम्बके यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि यमामृतातु ॐ एते सहस्रमयितं पाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां निरन्धिरसुरुद्रोमाविशान्तकः तेनान्नेनाप्यायुस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवोम् ॐ अग्ना विष्णो सजोषसेमावद्धन्तवाङ्गिरः युम्नैर्वाजभ्रागतम् ॐ वाजश्च मे प्रसवश्च मे प्रयदिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तं च माधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे हिंगानि च मे स्थानि च मे परोगंसि च मे शरीराणि च मे ॐ
ज्ञानिश्चयञ्च महाधिपत्यञ्च मे मन्युश्च मे धामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरस्मा च मे द्राभ्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मे अर्थं च मे अधृष्ट मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे समतिश्च मे ओम शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीरं च मे लयश्च मे अर्धं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुखं च मे शयं च मे सुषा च मे सुदिनं च मे ओम शान्ति शान्ति शान्तिः ओम तच्छंयोरावृणीमहे गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शान्ति शान्ति शान्तिः ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्वाप्यतिष्ठत्तशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमातो ज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामच्छासनानशने अभि तस्मात् विराट जायता विराजोऽधिपुरुषः स जातोऽत्यर्च्यतांश्च भूमि मथा पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्धमः शरद्धभिः सप्तास्यासन् परिधयः त्रिसप्तसमिधः पृताः देवा यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषु प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वभूतः संहृतं प्रसदाज्यं पशुपुस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः अर्थः सामान्यजज्ञिरे छन्दापुंसजज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावो हजज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कथिथाप्यकल्पयन् मुखं किमस्य गौ बाहु काबुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः पृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दशश्रोत्रादु तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवदनु यदास्ते धाता पुरस्ताद्यमुदा चहार शक्रः प्रविद्वान् प्रतिशश्च तस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयतन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथक्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः
अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च वप्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञवतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगात भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः सामे शान्ता शुचगुं शमयतु अन्तरिक्षगुं शान्तं दद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौ शान्तिर्दिशः शान्ति अवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्ति चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्ति रोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्ति रजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः न मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ रमयुतं वासा मृत्योमृत्याय हन्तवे तां यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसुरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो सर्वापमृत्युर्नश्यत्यायुर्वर्धतां दीर्घमायुः ॐ त्रयंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमयुतं वासा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वा नव यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीरुद्राय नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् श्री ॐ नमः शिवाय ॐ ज्येष्ठाय नमः श्रीरुद्राय नमः वस्त्रं समर्प्य श्री गन्धां धारयामि ओम भीमस्य देवस्य पत्न्यै नमः महतो देवस्य पत्न्यै नमो नमः निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः ओम सुवर्णाय नमः
ओम स्वर्णलिंगाय नमः ओम दिव्याय नमः ओम दिव्यलिंगाय नमः ओम भवाय नमः ओम भवलिंगाय नमः ओम सर्वाय नमः ओम सर्वलिंगाय नमः ओम शिवाय नमः ओम शिवलिंगाय नमः ओम प्रथमं शैलपुत्र्यै नमः द्वितीयं ब्रह्मचारिण्यै नमः तृतीयं चन्द्रघण्टायै नमः कुष्माण्डे चतुर्थायै नमः ओम पंचमं स्कन्दमात्रे नमः षष्ठं गात्यायिन्यै नमः सप्तमं कालरात्रे नमः अष्टमं महागौर्यै नमः नवमं सिद्धिदात्र्यै नमः श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै नमो नमः ओम श्री रुद्राय नमः ओम उमाद्राय नमः सदार्थं कदलीफलपूर्वक नारिकेल सकलपूर्वक शुष्क खर्जूर समेत शुष्क द्राक्षान्नवेदयं प्राणाय स्वाहा पानाय स्वाहा म्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि दिव्य वैभव निराधनन्द्रशयामि निराधनान्तरे शुद्धाचर्यं समर्पयामि नमस्करोमि ओम श्री